जन्म मृत्यु जरताप जन्म शान्तिदायिनि सर्वोपनिषदु दुष्टा शान्त्यातीता कलात्मिका गम्भीर गगनाधस्था गर्विता गानलोलुपा कल्पनारहिता काष्ठा कान्ता कान्तार्थ विग्रह कार्यकारण विमुक्ता कामकेली तरङ्गिता कनकनकनका लीला विग्रहधारिणि अजक्षय विनिर्मुक्ता मुक्ता क्षिप्रप्रसादिनि अन्तर्मुख समाराध्य बहिर्मुख सुदुर्लभ त्रयी त्रिवर्ग निलया त्रिष्ठा त्रिपुरमालिनि निरामया निरालम्बा स्वात्मा राम सुधाश्रुति संसार पङ्क निर्मग्ना समुद्धरण पण्डिता यज्ञप्रिया यज्ञकर्त्री यजमान स्वरूपिणि धर्माधारा धनाध्यक्षा धनधान्य विवर्धिनि विप्रप्रिया विप्ररूपा विश्वभ्रमणकारिणि विश्वग्रासा विद्रुमामा वैष्णवी विष्णुरूपिणि अयोनिरोनि निलया कूटस्था कुलरूपिणि वीरगोष्ठी प्रिया वीर नैष्कर्यानादरूपिणि विज्ञानकलनाकल्या विरद्धा वैदवासना तत्त्वाधिका तत्त्वमयी तत्त्वमर्धस्वरूपिणि सामगान प्रिया सौम्या सदा शिवकुटुम्बिनि सव्यापसव्य मार्गस्था सर्वमाग्निनिवारिणि स्वस्था स्वभाव मधुरा धीरा धीरा समज्ज।